श्रीविष्णुद्वादशनामस्तोत्रम्। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु, चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च, षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च, वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं, द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु, चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च, षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च, वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं, द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु, चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च, षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च, वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम् अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम् अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम् अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च। अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु, चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च, षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च, वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं, द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु, चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च, षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च, वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं, द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं, द्वितीयं केशवं तथा, तृतीयं पद्मनाभं तु, चतुर्थं वामनं तथा, पञ्चमं वेदगर्भं च, षष्ठं तु मधुसूदनं, सप्तमं वासुदेवं च, वाराहं चाष्टमं तथा, नवमं पुण्डरीकाक्षं, दशमं तु जनार्दनं, कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं। कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं। कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना। कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः। अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना। द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा। तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। शृणुध्वं मुनयः सर्वे गोपालस्य महात्मनः अनन्तस्य प्रमेयस्य नाम द्वादशकं स्तवम्। अर्जुनाय पुरा गीतं गोपालेन महात्मना द्वारकायां प्रार्थयते यशोदायाश्च सन्निधौ। अस्य श्रीदिव्यद्वादशनामस्तोत्रमहामन्त्रस्य फाल्गुन ऋषिः, अनुष्टुप् छन्दः, श्रीकृष्णः परमात्मा देवता, ॐ बीजं स्वाहेति शक्तिः, श्रीगोपालकृष्णप्रीत्यर्थे जपे विनियोगः। जानुभ्यामपि धावन्तं बाहुभ्यामतिसुन्दरं सकुण्डलालकं बालं गोपालं चिन्तयेद्बुधः। प्रथमं तु हरिं वन्द्यं द्वितीयं केशवं तथा तृतीयं पद्मनाभं तु चतुर्थं वामनं तथा पञ्चमं वेदगर्भं च षष्ठं तु मधुसूदनं सप्तमं वासुदेवं च वाराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं तु जनार्दनं कृष्णमेकादशं प्रोक्तं द्वादशं श्रीधरं तथा। एतद्द्वादशनामानि मया प्रोक्तानि फाल्गुना कालत्रये पठेद्यस्तु तस्य पुण्यफलं शृणु। चान्द्रायणसहस्रस्य कन्यादानशतस्य च अश्वमेधसहस्रस्य फलमाप्नोति मानवः। श्रीमहाभारतेरण्यपर्वणि श्रीकृष्णार्जुनसंवादे श्रीविष्णुद्वादशनामस्तोत्रं श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः।